त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात्। ॐ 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 त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात्। ॐ
पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात्।
पुष्टिवर्धनम् वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् त्र्यम्बकं यजामहे सुगन्धिं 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 पुष्टिवर्धनम् वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात्
त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात्
अमृता